ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराणं चतुर्थस्कन्ध षोडशोऽध्यायः। बंदीजनों द्वारा महाराज पृथु का स्तुति गाना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुखं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरुर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। मैत्रेय उवाच इति ब्रुवाणं नृपतिं गायका मुनिचोदिता तुष्टुभुस्तुष्टमनस तद्भागमृतसेवया। नालं वयं ते महिमानुवर्णने जो देववर्ज्यो बततारमायया वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पतीनामपि बभ्रूमूर्त्या। अथाप्युदारश्रवसः पृथुर्हरे कलावतारस्य कथा मृताद्युताम्। यथोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं वितन्वये। एष धर्मभृतां श्रेष्ठो लोकं धर्मे अनुवर्तयन् गोप्ता च धर्मसेतूनां शास्ता तत्परिपन्थिनाम्। एष वै लोकपालानां बिभर्त्यैकस्तनूतनु काले काले यथा भागं लोकयोरुभयोर्हितम्। वसुकाल उपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवत् विभुः। तितिक्षतक्रमं वैन्य उपार्या क्रमतामपि भूतानां करुणः सत्सत् आर्तानां क्षितिवृत्तिमान्। देवे वर्षत्यसौ देवो नरदेव वपुर्हरि कृष्णः प्राणः प्रजा ह्येष रक्षिष्यत्यञ्जसेन्द्रवत्। आप्याय तस्योलोकं वदनामृतमूर्तिना सानुरागावलोकेन विशदस्मितचारुणा। अव्यक्तवर्त्मैष निगूढकार्यो गम्भीरवेदा उपगुप्तवित्तः अनन्तमाहात्म्यगुणैकधामा पृथुप्रचेता इव संवृतात्मा।
दुरासदो दुर्विषः आसन्नोऽपि विदुरवत् नैवाभिभवितुं शक्यो वेनारण्योत्थितो नला अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासीन इवाध्यक्यो वायुरात्मेव देहिनां न दण्ड्यं दण्डयत्येष सुतमात्मदृशामपि दण्डयत्यात्मजमपि दण्ड्यं धर्मपथे स्थितः अस्या प्रतिहतं चक्रं पृथुरामानसाचलात् वर्तते भगवानर्को यावत् पतिगो गणैः रञ्जयिष्यति या लोक मयामात्मा विचेष्टितैः अथा ममाहुराजानां मनोरञ्जनकैः प्रजा दृढव्रतः सत्यसन्धो ब्रह्मण्यो वृद्धसेवक शरण्य सर्वभूतानां मानुषो दिनवत्सलः मातृभक्ति परस्त्रीषु पत्न्यार्मर्ध इवात्मनः प्रजासु पितृवत् स्निग्ध किङ्करो ब्रह्मवादिनां देहीनाम् आत्मवत्प्रेष्ठ सुहृदां नन्दिवर्धन मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिरतादृशो अयं तु साक्षात् भगवास्त्र्यधीशः कुटस्थ आत्मा प्रलयावतीर्णः यस्मिन्नविद्या रचितं निरर्थकं पश्यन्ति नानात्ममपि प्रतीतम् अयं भुवो मण्डलमोदयाद्रे गोपयुगुप्तय कवीरो नरदेवनाथ आस्थाय दैत्रं प्रथमात्तचापः पर्यश्यते दक्षिणतो तथार्कः अयं भुवमण्डलमोदयात्रे गोप्तैकवीरो नरदेवनाथ आस्थाय दैत्रं प्रथमात्तचापः पर्यश्यते दक्षिणतो यथार्कः अस्मै नृपाळा किल तत्र तत्र बलिं हरिष्यन्ति सलोकपाळा वस्यन्त येषां स्त्रियवादिराजं चक्रायुधं तद्दश उद्धरन्त्यः अयं महिमां दुदुहोधिराज प्रजापतिर्वृत्तिकरः प्रजानां जोलीलयान्वीन् ससरासकोट्या भिन्दन् समागामकरोद्रतेन्द्र अयं महिम्गां दुदुहेधिराज प्रजापतिर्वृत्तिकरः प्रजानां जोलीलयाद्रिन् स्वसरासकोट्या भिन्दन् समागामकरोद्रतेन्द्र विस्फुर्जन्ना जगमं धनुः स्वयं ददाचरत्मा ममीश्चहमाजौ तदा निलिल्योर्दिशि सन्तो लाङ्गूलमुद्यम्यं यथा मृगेन्द्र येषस्वमेधान् शतमाजहार सरस्वती प्रादुर्भावी अभावि यत्र अहारक्षिद्यस्य हयं पुरन्दरः शतक्रतुश्च रमे वर्तमाने एष स्वसद्मोपवने समेत्य सनत्कुमारं भगवन्तमेकम् आराध्य भक्ता लभतामूलं तद् ज्ञानं यतो ब्रह्म परं विदन्ति तत्र तत्र गिरिस्तास्ता इति विश्रुतं विक्रमः श्रुष्यत्यात्मा श्रिता गाथा पृथुः पराक्रम दिशो विजित्य प्रतिरुद्धचक्रः स्वतेजसोत्पाटितलोकशल्य सुरासुरेन्द्रैरुगोपीयमान महानुभावो भवितापतिर्भुव इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे षोडशोऽध्यायः भीमस्यापि रणे भङ्गो पुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।